श्रीमद् वाल्मीकिरामायणं बालकाण्डं त्रिपञ्चाशः सर्गः। तत्कल्पितविविधस्वाद्वनाधिना सपरिजनेन प्राप्तपरितोषेण विश्वामित्रेण अनेकधेन्वादिप्रतिनिधिनापि याच्यमानायाः शबलाया वसिष्ठेन विसर्जन अनङ्गीकरणम्। एवमुक्तावसिष्ठेन शबला शत्रुसूदन विदधे कामधुक् कामान् यस्य यस्येप्सितं यथा इक्षून्मधून्स्थता लाजान् मैरयांश्चवरासना वरासवान् पानानि च महाहानि भक्ष्यांश्चोच्छवचानपि ऊष्णाढ्यस्य यौदनस्यात्र राशयः पर्वतोपमाः मृष्टान्यन्नानि सूपांश दधिकुल्यास्तथैव च नानास्वादुरसानां च खाण्डवानां तथैव च भोजनानि सुपूर्णानि गौडानि च सहस्रशः सर्वमासीत् सुसन्तुष्टम् हृष्टपुष्टजनायुतं विश्वामित्रबलं राम वसिष्ठेन सुतर्पितम्। विश्वामित्रो हि राजर्षि हृष्टपुष्टस्तदा भवन् शान्तः पुरवरो राजा ब्राह्मणपुरोहितः सामान्यो मन्त्रिसहितः सभृत्य पूजितस्तदा युक्तः परमहर्षेण वसिष्ठम् इदमब्रवीत्। पूजितोऽहं त्वया ब्रह्मन् पूजार्हेण सुसत्कृतः श्रूयतामभिधास्यामि वाक्यं वाक्यविशारद गवां शतसहस्रेण दीयतां शबला मम रत्नं हि भगवन्नेतत् रत्नहारी च पार्थिवः तस्मान्मे शबलां देहि ममैषा धर्मतो द्विज। एवमुक्तस्तु भगवान् वसिष्ठो मुनिपुङ्गवः विश्वामित्रेण धर्मात्मा प्रत्युवाच महीपतिं नाहं शतसहस्रेण नापि कोटिशतैर्गवाम् राजन् दास्यामि शबलां राशीभिरजतस्य वा न परित्यागमर्हेयं मत्सकाशातरिन्दम। शाश्वती शबला मह्यं कीर्तिरात्मवतो यथा अस्यां हव्यं च कव्यं च प्राणयात्रा तथैव च आयत्तमग्निहोत्रं च बलिहोमस्तथैव च स्वाहाकारवषट्कारौ विद्याश्च विविधास्तथा आयत् तमत्र राजर्षे सर्वमेतन्न संशयः सर्वस्वमेतत् सत्येन मम तुष्टिकरी तथा कारणैर्बहुभिराजन्न दास्येष बलां तव। वसिष्ठेनैव मुक्तस्तु विश्वामित्रो ब्रवीत् तदा संरब्धतरमद्य अर्थं वाक्यं वाक्यविशारदः हैरण्यकक्षग्रै वैयान् सुवर्णान् कुशभूषितान् ददामि कुञ्जराणां ते सहस्राणि चतुर्दश हैरण्यानां रथानां च श्वेताश्वानां चतुर्यजां ददामि ते शतान्यष्टौ किङ्किणीकविभूषितान् हयानां देशजातानां कुलजानां महौजसाम् सहस्रे सहस्रमेकं दश च ददामि तव सुव्रत नानावर्णविभक्तानां वयस्थानां तथैव च ददाम्येकां गवां कोटिं शबलादीयतां मम यावदिच्छामि रत्नानि हिरण्यां वा द्विजोत्तम तावद् ददामि ते सर्वं दीयतां शबला मम। एवमुक्तस्तु भगवान्
विश्वामित्रेण धीमता न दास्यामीति शबलां प्राह राजन् कथञ्चन एतदेव हि मे रत्नम् एतदेव हि मे धनम् एतदेव हि सर्वस्वम् एतदेव हि जीवितम् दशश्च पौर्णमासश्च यज्ञाश्चेवाप्त दक्षिणाः एतदेव हि मे राजन् विविधाश्च क्रियास्तदा अतो मूलः क्रिया स वा मम राजन्न संशयः बहुना किं प्रलापेन न दास्ये कामदोहिनीम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे त्रिपञ्चाशः सर्गः।